Chapter 10, Sloka 32. Sarganam adirantascha. Sarganam adirantascha. Sarganam adirantascha. Madhyanchayvaham Arjuna. Madhyanchayvaham Arjuna. Madhyanchayvaham Arjuna. Sarganam adirantascha. Madhyanchayvaham Arjuna. सर्गानाम् आदिरन्तश्च मध्यञ्चैवाहमर्जुन सर्गानाम् आदिरन्तश्च मध्यञ्चैवाहमर्जुन सर्गानाम् आदिरन्तश्च मध्यञ्चैवाहमर्जुन सर्गानाम् आदिरन्तश्च मध्यञ्चैवाहमर्जुन अध्यात्मविद्याविद्यानाम् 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 वादप्रवदतामहम् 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 अध्यात्मविद्याविद्यानाम् वादप्रवदतामहम् अध्यात्मविद्याविद्यानाम् वादप्रवदतामहम् अध्यात्मविद्याविद्यानाम् वादप्रवदतामहम् अध्यात्मविद्याविद्यानाम् वादप्रवदतामहम् अध्यात्मविद्याविद्यानाम् वादप्रवदतामहम् सर्गानाम् आदिरन्तश्च मध्यञ्चैवाहमर्जुन अध्यात्मविद्याविद्यानाम् वादप्रवदतामहम्. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.